Namaste devotees. In this video, I am going to chant a very powerful Goddess Lakshmi mantra. By listening to this powerful mantra with devotion for complete 108 times, happiness, wealth and prosperity will be obtained. Good name and fame will be obtained and poverty will be removed. Before listening to the mantra, if you are new to the channel, subscribe the channel, press the nearby bell icon and select all option. Also comment as Om Namo Lakshmiye Namaha. अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्याम्। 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 अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा। विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्या। अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा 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 विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्याम्। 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 अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्याम् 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 अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्याम्। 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 अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्या। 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 अन्तर्गृहे हेमसुवेदिकायां सम्मार्जनालेपनकर्म कृत्वा विधानधूपातुलपञ्चवर्णं चूर्णप्रयुक्ताद्भुतरङ्गवल्या।